Escucha nada más. जय गणपति सद्गुण सदन कविवर बदन कृपा विघ्नहरण मंगलकरण जय जय गिरिजाला। Bluetooth pairing. Bluetooth connected. ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपवस्रवस्त्रवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्वन्वं नोतशक्तिसाधनम्। ॐ दीपाराधन दीप्तस्वयातवेदो बद्धं निर्वृतं मम अशोकष्टमह्यमावह जीवनं च दिशो दश ज्योतिष्मतीं त्वा साधयामि ज्योतिर्विदं त्वा साधयामि ज्योतिर्विदं त्वा साधयामि भास्पतीं त्वा साधयामि ज्वलन्तीं त्वा साधयामि मन्मला भवन्तीं त्वा साधयामि दीप्यमानां त्वा साधयामि रोचमानां त्वा साधयामि निजस्त्रां त्वा साधयामि बृहज्योतिषं त्वा साधयामि बोधचुम्बीं त्वा साधयामि जागृतीं त्वा साधयामि आजन्या केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंद विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर शंकर्षण वासुदेव प्रद्युम्न अनिरुद्ध पुरुषोत्तम मधोक्षज नारसिंह अच्युत जनार्दन उपेन्द्र हरये श्रीकृष्णाय नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषां विरोधिना ब्रह्मकर्म समारभे। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरोम् यजमानस्योपात्ता दुर्दक्षेद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं शुभार्थं च शुभे शोभने मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे त्रिशिरस्य वायुव्यप्रदेशे कृष्णा गोदावरीमध्ये समस्तदेवता ब्राह्मण हरिहरसन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन क्रोधं नाम संवत्सरे दक्षिणायने वर्षऋतौ भाद्रपदमासे शुक्लपक्षे चतुर्थ्यां वासरः वासरस्तु गुरुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गुणविशेषविशिष्टायां शुभतिथौ श्रीमान् गोत्रः नामधेयः श्रीमतः गोत्रस्य నామధేయస్య ఎవరి గోత్రము వారు పేరు కూడా చెప్పవలను. గోత్రస్య నామధేయస్య యజమానస్యోపాత్తాదక్షేశ్వర శ్రీ పరమేశ్వరం శ్రీ పరమేశ్వర ప్రీత్యర్థం శ్రీ వరసిద్ధి వినాయక దేవతాం వరసిద్ధి వినాయక దేవతా ప్రీత్యర్థం వరసిద్ధి వినాయక దేవతా పూజాం కరిష్యే. తదంగ కలశారాధనం కరిష్యే. కలశమునకు గంధము కుంకుమ పెట్టవలేను. కలశస్ముఖే విష్ణుకంఠే రుద్రస్తమాశ్రితः మూలే తత్ర స్థితో బ్రహ్మా మధ్యే మాతృణా స్మృతాः కుక్షౌ తు సాగరాः సర్వే సప్తద్వీపా వసుంధరా అగ్వేదోధర్వేదస్సాంవేదో హ్యశ్రవణः అంగైశ్చ దహితాः సర్వే కలశాంబుసమాశ్రితాः ఆ కలశేషు ధావతి పవిత్రే పరిషిచ్యతే ముక్తైర్యజ్ఞేషు వర్ధతే आपो वा इदगं सर्वं विश्वा भूतान्यापः प्राणा वा आपोन्नमापोऽमृतमापः सम्प्राणापो विराणापस्वराणापश्छन्दागुस्सापो ज्योतिगुष्यापो यजोगुष्यापस्तस्यमाप सर्वा देवता आपो भूर्भुवस्सु वराप ॐ। गंगे च यमुने चैव गोदावरी सरस्वती నర్మదే సింధు కావేరి జలేస్వం సన్నిధిం కురు. గ్లాసులో పుష్పం కూడా వేయవలెను. అనంతరేస్వం సన్నిధిం కురు. ఆజాంతు కలశ పూజార్థం మమాతృక్షయకారకాః కలశోదకేన పూజాద్రవ్యాన్ని సంప్రోక్ష్య. పుష్పముతోటి పూజాద్రవ్యాల మీద నీళ్లు చదవలేను. పూజాద్రవ్యాన్ని సంప్రోక్ష్య దేవం ఆత్మానం చ సంప్రోక్ష్య. ఓం असुनीते पुनरस्मासु चक्षुः पुनः प्राणमिहनो भोगं योक्वस्ते वसूर्यमुच्चरं तमनुमते वडयानस्वस्ति। अमृतं वै प्राणा अमृतमापः प्राणानेव यथा स्थानमुपह्वयते। स्थिरो भव अक्षतलवेवलेनु। स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनां भवस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानस्तम्भं श्रीमहागणाधिपतये नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्थं समर्पयामि मुखे आचमनीयं समर्पयामि। కొబ్బరికాయ కొట్టవలెను. या फलिनीर्याः फला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः। कलोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। वस्त्रम् अभिवस्त्रादुवसनान्यरुषाभिधेनो सुदुघाः पूजमानाः अभिचन्द्राभर्तवेनो हिरण्याभ्यस्वां रथनो देवसोम। वस्त्रयुग्मं समर्पयामि। यज्ञोपवीतं परमं पवित्रं।